ओं मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 31 पाठः गतपाठः प्रवृत्तः। अस्मिन् 31 पाठे सर्वादौ अस्माभिः प्रियाः पञ्च यस्य इत्यस्मिन् अर्थे प्रियपञ्चन् इति शब्दः यः भवति तस्य सर्वाणि रूपाणि प्रियपञ्चा, प्रियपञ्चानो, प्रियपञ्चानः, प्रियपञ्चानं, प्रियपञ्चानो, प्रियपञ्च्यः इत्यादीनि रूपाणि साधितानि। तत्रैव प्रियपञ्च्या, प्रियपञ्च्ये, प्रियपञ्च्यः, प्रियपञ्चः, प्रियपञ्ची इत्यादीनि अन्यानि अपि रूपाणि तत्र साधितानि। ततः तत्र एवं सप्तन् नवन् दशन् इत्यादीनि अन्यानि अपि रूपाणि भवन्ति इति तत्र मूले एव च तत्र उक्तं। ततः तत्र अष्टन आविभक्तौ नाम अष्टन् इति शब्दे विशिष्टानि रूपाणि अग्रे साधनीयानि वर्तन्ते इति कृत्वा अष्टन आविभक्तौ इति सूत्रम् अस्माभिः पठितुम् आरब्धम् पठितं च। अष्टनः आत्वं स्यात् हलादौ विभक्तौ इत्युक्तं। नाम हलादिः विभक्तिः यदा परतः भवति तदा अष्टन इत्यस्य यः नकारः तस्य नकारस्य स्थाने आत्वम् अर्थात् आकारान्तादेशः भवति इति तस्य अर्थः दृष्टः। ततः तत्र अष्टाभ्य औष् इति अग्रिमं सूत्रं पठितं। कृदाकारात् अष्टनः परयोः जश्शसोः औष् स्यात् इति तस्य अर्थः दृष्टः। तर्हि तत्र एका विशिष्टा जिज्ञासा अथवा पूर्वपक्षः उपस्थापितः यत् तत्र अष्टनशब्दः तादृशः यस्य नकारस्य स्थाने आकारः भवति ततः परतः जस् अपि च शस् इत्यस्य औष् इति आदेशः भवति, परन्तु अयम् औष् आदेशः तु अनुपपन्नः न सम्भवति। कुतः? यतोहि जसि परतः शसि परतस्तु शसि च परतः तु तत्र अष्टन् इत्यस्य नकारस्य आत्वमेव न खलु विहितं वर्तते वा न वा? आत्वम् एव च यदि नास्ति तर्हि औष् इति आदेशः अपि कथं स्यात्? यतोहि कृदाकारात् अष्टनः इत्येव उक्तम्। आत्वं च कुतः नास्ति? यतोहि हलादौ विभक्तौ परतः एव तदात्वम् उक्तम् इति। अतः तत्र उक्तम् अष्टभ्यः इति वक्तव्ये कृतात्वनिर्देशः जश्शसोः विषये आत्वं ज्ञापयति इति। नाम अष्टभ्यः इति वक्तव्ये क्व अष्टभ्य औष् इति वक्तव्ये कृतात्वनिर्देशः नाम आत्वनिर्देशः यः कृतः वर्तते क्व अष्टाभ्य औष् इति। जश्शसोः विषये आत्वं ज्ञापयति नाम जश्शसोः विषये अपि नाम जसि परतः शसि परतः अपि आत्वं भवति इति ज्ञापयति इति भावः। ततः तत्र जस् यदा परतः भवति शस्वा परतः भवति तदापि तत्र ज्ञापकवशात् आत्वं भवत्येव इति उक्तं। ज्ञापनेन आत्वं जसि शसि च परतः साध्यते। सम्यक्। ततः इदम् आत्वं वैकल्पिकं भवति, तत्रापि युक्तिः प्रदर्शिता। तत्र मूले उक्तं वैकल्पिकं चेदम् अष्टनः आत्वं नाम अष्टनः इदम् आत्वं विकल्पेन भवति। तत्र उक्तं कुतः नाम अष्टनो दीर्घात् इति सूत्रे दीर्घग्रहणात् ज्ञापकात् इति। नाम तत्र अष्टनो दीर्घात् इत्यत्र दीर्घग्रहणम् अन्यथा न क्रियेत। यदि सर्वत्र तत्र अष्टन इत्यस्य नकारः आत्वं प्राप्नोति एव अष्टा इति एवं रूपेण दीर्घान्तम् एव अस्माकं सविधे लभ्यते इति यदि भवति तर्हि तत्र अष्टनः तावदेव सूत्रं कुर्यात्। दीर्घात् इति वक्तव्यस्य का अपेक्षा? दीर्घत्वं तु तस्य सर्वत्र सर्वथापि लभ्यते एव।
अतः तत्र दीर्घग्रहणेन ज्ञायते आम् अयं दीर्घः नाम अस्य दीर्घाभावपक्षे अपि किञ्चन रूपं भवत्येव इति। एवं खलु। अतः तत्र अयं विशेषः अस्माभिः गते पाठे पठितः। सैद्धान्तिकी चर्चा एतावता एषा समग्रापि अस्माभिः अत्र कृता वर्तते। अधुना रूपाणि यानि वर्तन्ते तानि अग्रिमे पाठे अस्माभिः साधयिष्यन्ते। गतपाठस्य अन्ते व्याख्यायाः तत्र पङ्क्तयः इत्थम् अस्माभिः पठिताः। यदि तु अष्टनः आत्वं नित्यं स्यात् तर्हि अष्टभिः इति ह्रस्वान्तव्यावृत्तये क्रियमाणं दीर्घग्रहणम् अनर्थकं स्यात् व्यावर्त्याभावात्। नाम तत्र ह्रस्वान्तः एव नास्ति तर्हि तस्य व्यावर्तनमपि कुतः? परन्तु तथा नास्ति, ह्रस्वान्तमपि वर्तते, अतः तस्य व्यावर्तनम् अर्थात् निवृत्तिरपि अपेक्षितैव भवति इति भावः। अग्रे उक्तम् आत्वस्य विकल्पितत्वे तु तदभावपक्षे अष्टभिः इति व्यावर्त्यस्य सत्त्वात् दीर्घग्रहणम् अर्थवत्। अतः दीर्घग्रहणम् अष्टनः आत्वस्य वैकल्पिकत्वे ज्ञापकं भवति इत्यर्थः इति तत्र विकल्पः प्रतिपादितः। नाम अस्य आत्वस्य इदम् आत्वं तत्र विकल्पत्वं भजते अष्टनो दीर्घात् इति ज्ञापकवशात्। एवं खलु। ततः तत्र अग्रे उच्यते अष्टौ इति। एवं किल। अस्य पाठस्य अस्य हलन्तपुल्लिङ्गप्रकरणस्य 32 पाठः अधुना एषः अस्माकं क्रमे अग्रे भवति आरब्धः। सम्यक् तत्र कथयति। अष्टौ इति मूले अष्टौ इति रूपं प्रदत्तं खलु, तद्विषये कथयति। अष्टन् शब्दात् जश्चसोः औष् इति कथयति। नाम अष्टन् इति शब्दः भवति, तस्मात् अत्र जस् प्रत्ययः अथवा शस् प्रत्ययः विधीयते। अतः तस्य जस् इत्यस्य स्थाने तदेव ज्ञापकबलात् औष् इति आदेशः विधीयते। शस् इत्यस्य स्थाने अपि औष् इति विधीयते। नैव, आत्वं तु अत्र ज्ञापकबलात् आदौ विधेयं। तदेव तद् अग्रे च कथयन्नस्ति। आदौ एषः जश्चसोः औष् इति विधानं कथयन्नस्ति। आत्वशब्दात् जश्चसोः औष् षित्वात् सर्वादेशः इति उक्त्वा तदनन्तरं कथयन्नस्ति किम् अष्टाभ्यः इति निर्देशात् नकारस्य आत्वं सवर्णदीर्घः वृद्धिर्भावः। तर्हि औषादेशः यदि कर्तव्यः तर्हि वस्तुतः तत्र आत्वम् आदौ खलु सम्पादनीयम्। अत एव कृताकारात् अष्टनः इति वचनस्य सङ्गतिः। अतः व्याख्यातुः क्रमः तथा समीचीनः न भाति। आदौ तत्र किं वक्तव्यं जसि परतः शसि परतश्च। तत्र ज्ञापकबलात् नाम अष्टाभ्यः इति निर्देशात् नकारस्य आत्वमादौ सम्पादनीयं। किं जायते अष्टाजस् अष्टाशस्। नाम अष्ट आ जस् अष्ट आ शस् तदनन्तरं सवर्णदीर्घः कर्तव्यः। अष्टाजस् अष्टाशस्। अधुना जश्चसोः औष आदेशः भवितुम् अर्हति। कुतः? कृदाकारादष्टनः परयोः जश्चसोः औष् इति स्यात् इति औष् स्यात् इति खलु उक्तम्। अतः कृदाकारत्वं तु अधुना अत्र जातं वर्तते खलु। अतः ततः परमेव तत्र औषादेशोऽपि विधीयेत। एवं किल। औषादेशे च सति तद् वृद्धिः भवति, ततः परं वृद्धेः विधानं भवति। तदपि तत्र उक्तमेव वृद्धिरिति भावः, नाम वृद्धिः प्रवर्तते इति। अतः अष्टौ इति रूपं सिद्ध्यति। द्विवचने क्षन्तव्यः, द्वितीयायां विभक्तौ अपि अष्टौ इत्येव रूपं तत्र भवति।
अग्रे तत्र उच्यते सवर्णदीर्घः वृद्धिरिति भावः। नाम सवर्णदीर्घः भवति अष्ट आ नाम नकारस्य स्थाने विधानात् परं वृद्धिरिति भावः इति सर्वं साधितम् अष्टौ इति रूपं च निर्मितं सिद्धं सम्यक्। अग्रे उच्यते परमाष्टाविधि कथयति अष्टाभ्य औष् इत्यस्य आङ्गत्वात् तदन्तेऽपि प्रवृत्तिरित्यर्थः। वानवः अङ्गाधिकारे इदं वर्तते अतः तदन्तेऽपि प्रवृत्तिम् अर्हति अथवा तदन्तेऽपि अस्य प्रवृत्तिः भवति इति भावः। एवं खलु अतः प्रकृते तत्र तदेव एते नाम परमाः च इमे अष्ट च एवं खलु अतः परमाष्टन् इति भवति। अतः जसि वा शसि वा परतः प्रक्रिया पूर्वदेव भवति। आदौ आत्वं भवति सवर्णदीर्घः भवति परमाष्टा जस् परमाष्टा शस् तदनन्तरं जश्शसोः क्षन्तव्यः अष्टाभ्यः औष् इत्यनेन तत्र जसः स्थाने शसौ वा स्थाने औषादेशे सति परमाष्टौ इति रूपं तत्र सिद्धं भवति। एवं खलु ततः तृतीयाविभक्तेः एकवचनस्य रूपं दत्तम् अष्टाभिः इति कथयति व्याख्याता। हलादौ आत्वे औष् नाम हलादिः विभक्तिः यदा परतः भवति तदा भिस् इति हलादिः विभक्तिः वर्तते। एवमग्रे भ्यस् इत्यपि आगमिष्यति हलादिः विभक्तिः। एवं किल अतः तदेव आत्वे सवर्णदीर्घः नाम आत्वं भवति सवर्णदीर्घः च भवति। कथम् अष्टन भिस् इति खलु स्थितिः भवति। नकारस्य आत्वम् अष्ट आभि सवर्णदीर्घः अष्टाभिस् सस्य ऋत्वविसर्गे सति अष्टाभिः इति रूपं सिद्धं भवति। अग्रे कथयति अष्टानाम् आं ततः पूर्वं तत्र चतुर्थी बहुवचनस्य रूपं दत्तमस्ति खलु अष्टाभ्यः एकवचनं द्विवचनं तु नास्ति वा न वा। ततः पञ्चमी बहुवचनस्यापि रूपं दत्तं वर्तते किम् अष्टाभ्यः अत्रापि तदेव अष्टन आविभक्तौ इत्यनेन आत्वं भवति अष्टाभ्यः इति प्रयोगः भवति। ततः अष्टानाम् इति भवति। तत्र व्याख्यात्रापि उक्तं वर्तते अष्टानाम् इति कथयति आदौ नुटि कृते सति हलादित्वात् आत्वं नाम अष्टन् आम् एवं खलु षट्चतुर्भ्यश्चित्तेन नुट् भवति खलु तर्हि अष्टन् न आम् अष्टन आम् अष्टन नाम् इत्यवस्थायां हलादित्वं सम्पद्यते इति कृत्वा अष्टन आविभक्तौ इत्यनेन आत्वं भवति। अष्ट आ आम् सवर्णदीर्घः अष्टा क्षन्तव्य आम् इति न नाम् अष्टा नाम् अष्टानाम् इति रूपं तत्र बहुवचने नाम षष्ठीविभक्तेः बहुवचने इदं च रूपं तत्र सिद्धं भवति। अत्र कश्चन विचारः अस्ति उच्यमानः कथयति न च नान्तत्व किं कथयति न च नान्तत्वप्रयुक्त षट्संज्ञकशब्दसन्निपातम् उपजीव्य प्रवृत्तस्य अनुटः तद्विघातकत्वं प्रति क्षन्तव्यः तद्विघातकत्वं प्रति कथं निमित्तत्वमिति वाच्यम् इति। नाम अत्र अयं पूर्वपक्षः वर्तते अस्माभिः तत्र आत्वं खलु विहितं नकारस्य आकारः इति विहितः खलु सः च कदा शक्तः यदा परतः नुडागमः जातः तदेव आदौ नुटीकृते तत् नुटीकृते सति हलादित्वात् आत्वं नाम नुटि सति नाम् इति परतः लभ्यते तस्य च हलादित्वं भवति अतः तत्र आत्वं विधीयते एवं खलु। तत्र इदं शङ्क्यते नाम नुट आगतः अतः एव अस्य नकारस्य आकारत्वेन परिवर्तनं जातं खलु नकारस्य विघातः खलु जातः।
नुट् च यः उत्पन्नः वर्तते सः नकारान्तम् आदाय एव अष्टन् इति आदाय एव कुतः षट्चतुर्भ्यश्च षट्संज्ञा वर्तते अतः नुडागमः भवति अन्यथा न शक्यते स्म एवं किल तत्रैव उच्यमानं वर्तते न च नान्तत्वप्रयुक्तषट्संज्ञकशब्दसन्निपातम् उपजीव्य एवं खलु नान्तत्वप्रयुक्तषट्संज्ञकसन्निपातम् उपजीव्य प्रवृत्तस्य नुटः नाम तदेव नान्तत्वमादाय नान्तत्वस्य षट्संज्ञकत्वमादाय तत्र नुट् प्रवृत्तः अयं नुट् इदानीं तस्यैव नान्तस्य विघातकः न भवति अथवा तस्यैव विघातकम् आत्वं प्रति कथं निमित्तम् इति वाच्यं नाम तदात्वं प्रति कथं वा निमित्तं भवितुमर्हति इति न वक्तव्यम् कुतः कथ्यते न हि षट्सन्निपातेन जातस्य नुटः आत्वेपि तद्विघातकत्वं नाम षट्सन्निपातेन यः नुट् उत्पन्नः वर्तते एवं खलु तत्कारणात् आत्वं यद् जातं वर्तते हलादिविभक्तिः परतः लभ्यते इति कारणात् आत्वेपि तद्विघातकत्वं नाम तस्य विघातकत्वम् एव नास्ति कुतः विघातकत्वं नाम न स्थाने यः आजातः वर्तते तद्विघातकत्वं नास्ति वस्तुतः कुतः कथयति कृतात्वे अपि नाम आत्वं कुर्मः चेदपि स्थानिवत्वेन षट्त्वसत्त्वात् नाम स्थानिवद्भावेन तस्मिन् आकारे षट्त्वधर्मः तु तिष्ठत्येव खलु एवं खलु अतः तस्य विघातकत्वं न भवति नकारे सति किं स्वीकर्तव्यं वर्तते नकारे सति नान्तत्वात् षणान्ताषट् इत्यनेन षट्संज्ञा खलु साधनीया सा षट्संज्ञा तु एवमपि न गच्छति कुतः न अपगच्छति कुतः कुतो न अपगच्छति इति चेत् स्थानिवद्भावेन तत्र षट्त्वं तिष्ठत्येव षट्संज्ञा भवत्येव इति भावः अतः विघातकं यत्किमपि अत्र नास्ति कथयति शमामष्टानां दीर्घश्चनि इति निर्देशेन अत्र सन्निपातपरिभाषायाः अनित्यत्वाश्रयणाच्च इति भावः भोः अस्तु भवता यदि स्थानिवद्भावद्वारा अत्र षट्त्वम् एव षट्त्वं नापगच्छति अथवा षट्त्वस्य अपायः अथवा हानिर्नास्ति इति यदि भवता उच्यमानं वर्तते तर्हि शमामष्टानां दीर्घश्चनिः अत्र ऋषिवचनमेव अस्ति ऋषिणा एव अष्टानाम् इति प्रयोगः कृतः वर्तते वा न वा अतः इत्यादिनिर्देशेन नाम तत्र अत्रापि अष्टानाम् इति प्रयोगः कृतः दृश्यते इति कृत्वा अत्र सन्निपातपरिभाषायाः अनित्यत्वाश्रयेण नाम सन्निपातपरिभाषा अत्र न प्रवर्तते कुतः तस्याः अनित्यत्वात् अनित्यत्वे च अष्टानाम् इति प्रयोगः कारणं भवति अन्यथा अष्टानाम् इति प्रयोगं न करोति स्म एवं किल अष्टन् इत्यत्र यः नकारः वर्तते तस्य आत्वरूपेण विघातकत्वम् अथवा परिवर्तनम् अथवा आ इति आदेशः तस्य स्थाने न विधीयते स्म परन्तु दृश्यते यदि तर्हि सन्निपातपरिभाषायाः अनित्यत्वमेव तत्र वक्तव्यं भवति नान्यत् इत्युच्यते एवं खलु ततः अग्रे कथयति इङ्गितं करोति मूलं प्रति आत्वाभाव इति पश्यन्तु मूले उक्तं खलु आत्वाभावपक्षे अष्ट इत्यादि पञ्चवत् इति नाम यस्मिन् पक्षे तत्र आत्वम् एव न भवति तस्मिन् पक्षे पञ्चन् इति शब्दवत् रूपाणि भवन्ति इति भावः तर्हि तदेव कथयति अष्टमो दीर्घात् इति दीर्घग्रहणेन आत्मविकल्पस्य ज्ञापितत्वात् इति भावः
तत्पूर्वमेव अस्माभिः सा युक्तिः पूर्वमेव पठिता। अन्यथा अष्टनो दीर्घात् इत्यत्र दीर्घात् इति न कथयेत् मानवः। कथयति दीर्घग्रहणेन आत्वविकल्पस्य ज्ञापितत्वात्, नाम दीर्घग्रहणेन अत्र आत्वस्य विकल्पः ज्ञापितः वर्तते, अतः कारणात्। कथयति यद्यपि अष्टनो दीर्घात् इति सूत्रे शसादिविभक्तिषु परतः स्वरविधायके दीर्घग्रहणं शसादिषु एव आत्वविकल्पं ज्ञापयितुं शक्नोति, न तु जसि, तथापि ज्ञापकस्य सामान्यापेक्षत्वात् जस्यपि आत्वविकल्पः इति भावः। तत्र कश्चन विचारः उपस्थाप्यमानः वर्तते। नाम पुनः पठामः एकवारं। यद्यपि अष्टनो दीर्घात् इति सूत्रे शसादिविभक्तिषु परतः, नाम शसादयः विभक्तयः याः वर्तन्ते तासु परतः स्वरविधायके दीर्घग्रहणं शसादिषु एव आत्वविकल्पं ज्ञापयितुं शक्नोति। एवं खलु, नाम स्वरविधायके सूत्रे अष्टनो दीर्घात् अत्र यद् दीर्घग्रहणं कृतं वर्तते तद् शसादिषु एव आत्वविकल्पं ज्ञापयितुं शक्नोति, न तु जसि। एवं खलु, यतोहि वयम् अष्टनो दीर्घात् इति पठिष्यमाणस्य सूत्रार्थमपि यदि चर्चयामः तर्हि स्पष्टता काचित् स्यात्। तत्र उच्यते अष्टनो दीर्घान्तात् सर्वनामस्थानविभक्तिः उदात्ता भवति, असर्वनामस्थानविभक्तिः उदात्ता भवति इत्युच्यते। तर्हि अत्र तु जस् नाम जसपरकत्वम् अथवा जस् विभक्तिः या वर्तते सा तु सर्वनामविभक्तित्वं खलु भजते, तस्याः तु सर्वनामविभक्तित्वम् अस्ति एव। अत एव तत्र आक्षिप्तं। पुनः पश्यन्तु, अष्टनो दीर्घात् इति सूत्रे शसादिविभक्तिषु परतः स्वरविधायके दीर्घग्रहणं शसादिषु एव आत्वविकल्पं ज्ञापयितुं शक्नोति, न तु जसि। तथापि ज्ञापकस्य सामान्यापेक्षत्वात् जसि अपि आत्वविकल्पः इति भावना। ज्ञापकं तु सामान्यापेक्षत्वं भजते एकत्र, नाम शसादौ परतः तथा ज्ञापकत्वं भजति चेत् तद् जसि परतः अपि तादृशं ज्ञापकत्वं, तस्य ज्ञापकत्वस्य जसि परतः अपि प्रवृत्तिः भवत्येव। ज्ञापकानां सामान्यापेक्षत्वम् इति पक्षम् आश्रित्य। यद्यपि मूले अयं विचारः न उक्तः तथापि अवगन्तुं शक्यः, यतोहि एतत् सम्बद्धाः विषयाः सर्वेपि अत्र श्रूयमाणाः पठ्यमानाः वा वर्तन्त एव। एवं खलु। तदेव उक्तं, तदेव एतत् प्रतिपादितम्। इदानीम् अग्रे विचारः अत्र क्रियते। यथा प्रियपञ्चन्, प्रियाः पञ्च यस्य इति प्रियपञ्चन् इति शब्दः यः साधितः तस्य च रूपाणि यथा साधितानि, तत्सदृशः एव कश्चन विचारः अत्रापि क्रियमाणः अस्ति। कथयति प्रियाः अष्टौ यस्य इति बहुव्रीहौ, अष्टौ यस्य प्रियाः वर्तन्ते अथवा प्रियाः अष्टौ यस्य इत्येव विग्रहः युज्यते। न अष्टौ प्रियाः यस्य इत्यपि वक्तुं शक्नुमः, परन्तु तत्र विशेषणपदं यद्भवति बहुव्रीहौ अथवा सप्तम्यन्तं यद्भवति तस्य पूर्वनिपातः सामान्येन उच्यते। अस्तु, किं कथयति प्रिया अष्टौ यस्य इति बहुव्रीहौ प्रियाष्टनशब्दः विशेष्य निघ्नः एकद्विबहुवचनान्तः। अष्टनशब्दस्तु नित्यबहुवचनान्तः, परन्तु प्रियाष्टनः इति इदानीं
बहुव्रीहौ सम्पन्नः इति कृत्वा तस्य विशेषणत्वं भवति। बहुव्रीहौ सम्पन्नानि रूपाणि सर्वदा विशेषणभूतानि एव भवन्ति प्रायशः, एवं खलु। किमुच्यते? विशेष्यनिघ्नः एकद्विबहुवचनान्त, नाम एकवचनान्तोऽपि भवति बहुवचनान्तोऽपि भवति इति। तत्र विशेषमाह, तत्र विशेषं कथयति इति भावः। गौणत्वे द्विती, मूले उक्तं गौणत्वे तु आत्वाभावे राजवत् इति। अत्रापि पक्षद्वयं वर्तते। आत्वपक्षः एकः वर्तते, आत्वाभावपक्षः च अपरः वर्तते। अतः पक्षद्वयमपि आदाय वयम् अत्र रूपाणां सिद्धिं करिष्यामः इति स्मर्तव्यम्। अतः तत्र उक्तं गौणत्वे द्वितीति व्याख्यात्रा इङ्गितं कृतं मूले। गौणत्वे तु आत्वाभावपक्षे राजवत्, नाम गौणत्वं यदा वर्तते, गौणत्वं च क्व बहुव्रीहौ एव किल, तदा तत्रापि आत्वाभावे, नाम आत्वस्य अभावः यस्मिन् पक्षे न भवति। यतोहि आत्वस्यापि विकल्पः अष्टनो दीर्घात् इति कृत्वा आत्वस्यापि विकल्पः खलु उक्तः वर्तते। अतः तत्र राजवत् रूपाणि भवन्ति। सुटि परतः कथयति अग्रे व्याख्यातारं पश्यन्तु। अष्टनशब्दार्थस्य अप्राधान्ये सति इत्यर्थः। नाम अष्टनशब्दः यः वर्तते तस्य प्राधान्यं यत्र न भवति, एवं खलु। अप्राधान्ये सत्येव, अप्राधान्ये सत्येव आत्वाभावः, नाम आत्वस्य अभावो भवति इति भावः। समीचीनं। ततः उच्यते अष्टनो दीर्घात् इति। दीर्घग्रहणेन आत्वस्य वैकल्पिकत्वज्ञापनात् इति भावः। इति पूर्वम् अस्माभिः अस्य वैकल्पिकत्वं ज्ञापितं वर्तते, तद् वयं जानीमः। तस्य च अत्रापि प्रवृत्तिः भवत्येव। वा न वा? अग्रे कथयति राजवदिति, एवं खलु। नाम राजवद्रूपाणि भवन्ति, कथयति प्रायेण इति शेषः। नाम प्रायेण राजवत् इति वक्तव्यानि, यतोहि सर्वाणि अपि राजवत् एव भवन्ति इति न। अग्रे यतोहि तत्र कश्चन विशेषः अग्रे वक्ष्यते, द्रक्ष्यते। तथापि प्रायेण राजवत् भवन्ति यस्मिन् पक्षे आत्वं न भवति, अष्टन इत्यस्य आ इति न भवति इति। तर्हि कानि रूपाणि कथयति? प्रियाष्टा, प्रियाष्टानौ, प्रियाष्टानः इति। प्रियाः अष्टौ यस्य, अष्टयस्य इति विग्रहे। द्वितीयायां विभक्तौ प्रियाष्टानं, प्रियाष्टानौ इति च रूपं तत्र द्वितीयायां भवति, एवं खलु। ततः शसि विशेषः वर्तते। कथयति प्रियाष्टन इति। मूले पश्यन्तु, शसि प्रियाष्टनः। कुतः? अल्लोपो नः इति अकारलोपः। अल्लोपो नः इति सूत्रस्य प्रवृत्तिः भवत्येव खलु, यतोहि भत्वमपि वर्तते, अर्थात् भसंज्ञा अपि अस्त्येव इति। अतः अल्लोपो नः इत्यनेन तत्र अकारलोपो भवति इति भावः। अग्रे कथयति ननु अल्लोपे, अल्लोपात् परं तत्र रूपं दत्तं खलु प्रियाष्टनः इति। प्रियाष्टनः इति खलु रूपं दृश्यते, परन्तु तत्र कश्चन पक्षः उपस्थाप्यते। ततः परं तस्य समर्थनं वा निरासो वा इति वक्ष्यते अग्रे। आदौ कथयति ननु कृते अल्लोपे, अर्थात् प्रियाष्टन् शस्, शसः अस् अवशिष्यते। प्रियाष्टन् अस् इत्यवस्थायाम् अकारस्य लोपः क्रियते केन? अल्लोपो नः इत्यनेन। कथयति नकारस्य ष्टुत्वेन अणत्वं कुतो न इत्यतः, एवं खलु। प्रियाष्टन्
स्तोः सः स्तुः कः नकारः अर्थात् तस्य ष्टुना योगे ष्टुत्वं स्यात्। ष्टुः कः टकारः तद्योगे ष्टुत्वं स्यात् नाम नकारस्य तत्र ष्टुत्वेन अणत्वं स्यात् इति तदेव कथयति। यतोहि नकारस्य स्थाने तद्वर्गीयः पञ्चमः एव णकारोऽपि तस्य स्थाने आगमिष्यति खलु। तदेव उच्यते ननु कृते अल्लोपे नकारस्य ष्टुत्वेन अणत्वं कुतो न स्यात् इत्यत आह। नाम ष्टुत्वेन अणत्वं कुतः न स्यात्। अणत्वस्य प्राप्तिः तु दृश्यते। नाम ष्टुत्वप्रयुक्ताणत्वप्राप्तिः अथवा ष्टुत्वलब्धणत्वप्राप्तिः इत्यत आह। नाम अतः तत्र समाधानं कथयति। किं कथयति? इहेति। पश्यन्तु, इहेति इह पूर्वस्मादपि विधौ अल्लोपस्य स्थानिवद्भावान् नष्टुत्वम्। एवं खलु। तत्र पूर्वस्मादपि विधौ अल्लोपः तत्र स्थानिवद्भावः भवति इति अचः परस्मिन् पूर्वविधौ इत्येतस्मिन् विषये अस्माभिः तत्र यूषन् इति शब्दसाधनवेलायां तत्रापि यूषणः इति बहुवचनस्य रूपसिद्धिवेलायां तत्र विमर्शः कृतः खलु। एवं किल। अतः तत्र तदेव नाम पूर्वस्मादपि विधौ अल्लोपस्य स्थानिवद्भावं नष्टुत्वं। नाम अल्लोपः यः अत्र लुप्तः सः स्थानिवद्भावं प्राप्य स्थानिवद्भावं प्राप्नोति नाम अवद्भावं प्राप्नोति। अतः अत्र ष्टुत्वम् अपि न भवति प्रियाष्टनः इत्यत्र। तदेव अग्रे कथयति इह अल्लोपस्य स्थानिवद्भावान् नष्टुत्वम् इत्यन्वयः। अल्लोपः यः वर्तते सः स्थानिवद्भावं प्राप्नोति। स्थानिवद्भावं प्राप्नोति इति कृत्वा प्रकृते ष्टुत्वमपि न भवति इति भावः। समीचीनम्। अग्रे कथयति अल्लोपस्य स्थानिवत्वे सति यदा तत्र स्थानिवद्भावः भवति तदा अकारव्यवहितत्वान्न ष्टुत्वम् इति भावः। नाम अकारेण व्यवधानं खलु भवति षकारटकारयोः मध्ये, नैव टकारनकारयोः मध्ये। अतः ष्टुत्वं न भवति। ष्टुत्वाय तु परतः अव्यवहितः एव नकारः खलु अपेक्षितः। अग्रे कथयति ननु स्थानिनि सति यत्कार्यं तदेव आदेशे अतिदिश्यते। यत्कार्यं तत्र अनुस्वारः कर्तव्यः। स्थानिनि सति यत्कार्यं भवति तदेव आदेशे अपि अतिदिश्यते। स्थानिनि सति यत्कार्यं न भवति तदा आदेशेऽपि न भवति। एवं खलु। इत्येवं कार्याभावस्तु नातिदिश्यते। कार्याभावास्तु इति जातं वर्तते तद् वस्तुतः एकवचनत्वेन एव तत्र ज्ञेयः। कार्याभावस्तु नातिदिश्यते नाम स्थाने सति यत् कार्यं भवति तदेव स्थानिनि सति यत् कार्यं न भवति तदादेशे न भवति इत्येवं रीत्या कार्याभावस्तु न खलु आदिश्यते। अन्यथा नायकः इत्यादौ आय आद्यभावप्रसङ्गात् इति स्थानिवत् सूत्रे स्थितं। नाम नायकः इत्यत्र आयादेशः एव न स्यात्। आयादयः आदेशः नाम नायकः पावकः इत्यादौ आयादेश किमुच्यते आयाद्यभावप्रसङ्गात् नाम आयादयः आदेशः एव तत्र न स्युः इति स्थानिवद्भावसूत्रे स्थितं। नाम स्थानिवद्भावसूत्रे इति उच्यते। एवं खलु। यतोहि प्रकृते सिद्धान्तः अयं वर्तते किम् स्थानिनि सति यत्कार्यं तदेव आदेशे अतिदिश्यते। स्थानिनि सति यत्कार्यं न भवति तदा आदेशे न भवति
एतादृशं कार्याभावं नातिदिश्यते इति तु न वक्तव्यम् इति तत्र उच्यमानं वर्तते। कथयति तस्माद् अल्लोपस्य स्थानिवत्वात्, नाम अल्लोपस्य स्थानिवद्भावः भवति। स्थानिवत्वात् नष्टुत्वम् इति अनुपपन्नं, नाम ष्टुत्वं यद् भवति तत्तु एवं रीत्या चेत् नोपपद्यते वा न वा? यतोहि स्थानिनि सति तत्र यत्कार्यं तदेव अतिदिश्यते, परन्तु स्थानिनि सति तु तत्र ष्टुत्वमेव न खलु भवति। स्थानिनि सति ष्टुत्वं को भवति? अतः स्थानिनि सति ष्टुत्वम् एव न भवति। तर्हि तदेव नाम आदेशः यः भवति लोपादेशः, तत् आदेशे अपि न भविष्यति, न भवति इति। अतः तस्मात् अल्लोपस्य स्थानिवत्वात्, नाम अल्लोपस्य स्थानिवद्भावात् नष्टुत्वं भवति इति यः सिद्धान्तः अत्र उच्यमानः वर्तते सः अनुपपन्नः वा न वा? कथञ्चित् अत्र ष्टुत्वं तु न भवत्येव, तर्हि एषा कल्पना कुतः? एवं खलु। अतः तत्र कथयति अचः परस्मिन् इति सूत्रं तु यद्यपि स्थानिनि सति यत् कार्यं न भवति तदादेशेऽपि न भवति इत्येवं कार्याभावस्य अतिदेशकम्। एवं खलु। तथापि न तस्य अत्र प्रवृत्तिरस्ति, नाम तस्य अत्र प्रवृत्तिरेव नास्ति। कुतः? स्थानिभूतात् अचः पूर्वस्य एव विधौ तत्प्रवृत्तेः। इह तु स्थानिभूतात् अचः परस्य ष्टुत्वप्रवृत्तेः इत्यतः आह, नाम अत्र तु स्थानिभूतात् अचः परस्य ष्टुत्वस्य विषयः उच्यमानः वर्तते। पूर्वस्मादपि विधौ, मूले उक्तं खलु इह पूर्वस्मादपि विधौ अल्लोपस्य स्थानिवत्वान्नष्टुत्वम्। स्थानिभूतात् अचः पूर्वस्मात् परस्यापि विधौ स्थानिवत्वाभ्युपगमात् इति भावः वा न वा? अतः प्रकृते स्थानिवद्भावत्वेन तत्र यः लोपः अस्ति सः अकारधर्मं प्राप्नोत्येव इति ष्टुत्वस्य विषये गम्यमाने। अतः तत्र अग्रे उच्यते स्थानिवत्वाभ्युपगमात् इत्यर्थः इत्युक्तमेव। अग्रे कथयति न च पूर्वत्रासिद्धेन स्थानिवत् पूर्वत्रासिद्धीयेन स्थानिवत् इति निषेधशङ्क्यः। पूर्वत्रासिद्धीये स्थानिवद्भावो न भवति इति न वक्तव्यम्। तस्य दोषः संयोगादिलोपलत्वणत्वेषु इति तन्निषेधात्। तस्य तु दोषः वक्तव्यः अथवा निषेधः वक्तव्यः कदा? संयोगान्तस्य संयोगादिकार्यं यदि कर्तव्यं, लोपलत्वणत्वेषु लोपविषयकं कार्यं यदि कर्तव्यं, नैव संयोगादिलोपकार्यं यदि कर्तव्यम् अथवा लत्वं कर्तव्यम् अथवा अणत्वं कर्तव्यम् इत्येतेषु कार्येषु एतच्च पूर्वम् अस्माभिः पठितं वर्तते एव। एवं खलु। कथयति अट्कुवाङ्नम् इति णत्वं तु न शङ्क्यं, नाम अट्कुवाङ्नम् इति णत्वं भवति इत्यपि न शङ्क्यं। कुतः? टकारेण व्यवधानात्, टकारेण अत्र व्यवधानं वर्तते इति कृत्वा। एवं खलु। अग्रे कथयति शब्दकौस्तुभे तावत् तस्य दोषः संयोगादिलोपलत्वणत्वेषु इत्यत्र णत्वग्रहणं मास्तु इत्युक्तं, नाम णत्वग्रहणम् अत्र न भवतु। तद्रीत्याप्याह, नाम तद् रीत्यापि कथयति समाधानं तत्र। बहिरङ्गस्य अल्लोपस्य असिद्धत्वाद्वा इति मूले पश्यन्तु। कार्यकालपक्षे बहिरङ्गस्य अल्लोपस्य असिद्धत्वाद्वा एवं खलु। नाम कार्यकालपक्षमाश्रित्य तत्र बहिरङ्गः यः अल्लोपः वर्तते तस्य असिद्धत्वम् अत्र मन्तव्यं वा न वा? तदेव कथयति अल्लोपः अङ्गसंज्ञा भसंज्ञापेक्षत्वात् बहिरङ्गः।
असंज्ञाम् अपेक्षते, भसंज्ञाम् अपेक्षते, अधिकाः अपेक्षाः वर्तन्ते अस्य, अतः बहिरङ्गः वर्तते। ष्टुत्वं तु तदपेक्षया अल्पापेक्षत्वात् अन्तरङ्गम् वा न वा? ष्टुत्वं तु अन्तरङ्गं भवति। तस्मिन् कर्तव्ये नाम तस्मिन् ष्टुत्वे कर्तव्ये बहिरङ्गस्य अल्लोपस्य असिद्धत्वात् अकारव्यवहितत्वात् नष्टुत्वम् इत्यर्थः। नाम अकारव्यवधानं भवति, अतः तत्र ष्टुत्वं न भवति इति अर्थः तत्र उच्यते। समीचीनम् इति अत्र ष्टुत्वनिवारणार्थं केचन उपायाः उक्ताः तावदेव। अग्रे कथयति पुनः, नाम मूले या पङ्क्तिः वर्तते बहिरङ्ग नाम कार्यकालपक्षे बहिरङ्गस्य अल्लोपस्य असिद्धत्वाद् वा इति, तद्विषये एव पुनः कश्चन पक्षः अस्ति, तस्य च निरासः वर्तते। कथयति ननु यथोद्देशपक्षे असिद्धं बहिरङ्गमन्तरङ्गे इति षाष्ठीं परिभाषां प्रति ष्टुत्वस्य असिद्धतया अन्तरङ्गाभावेन परिभाषायाः अप्रवृत्तेः। एवं खलु? कथम् इह अल्लोपस्य असिद्धत्वम् इत्यतः आह, नाम यथोद्देशपक्षे तु असिद्धत्वं न भवति खलु, पूर्वमस्माभिः पठितं खलु। यथोद्देशपक्षे असिद्धं बहिरङ्गमन्तरम् इति षाष्ठीं परिभाषां प्रति, नाम षष्ठाध्याये या परिभाषा पठ्यते तां प्रति ष्टुत्वस्य असिद्धतया, ष्टुत्वस्य असिद्धतया नाम ष्टुत्वम् असिद्धं भवति इति कृत्वा अन्तरङ्गाभावेन, नाम अन्तरङ्गत्वं च तस्य न भवति इति कृत्वा परिभाषायाः अप्रवृत्तेः, परिभाषा तत्र न प्रवर्तते। कुतः? असिद्धं बहिरङ्गमन्तरङ्गे। कथमिह अल्लोपस्य प्रवृत्तिः, नाम अल्लोपस्य अत्र प्रवृत्तिः कथं भवति? अयं सिद्धान्तः पूर्वं पठितः अस्ति, राज्ञः इत्यादि रूपसाधनवेलायाम् इति भवन्तः स्मरेयुः। इत्यतः आह, अतः कथयति कार्यकालपक्षे इति मूले पश्यन्तु, कार्यकालपक्षे बहिरङ्गस्य अल्लोपसिद्धत्वात् वा इति। नाम कार्यकालपक्षे प्रकृते बहिरङ्गस्य अल्लोपस्य असिद्धत्वात् वा अत्र ष्टुत्वं निवारयितुं शक्यते, वारयितुं शक्यते इति कथयति। लक्ष्यानुरोधादिह यथोद्देशपक्षः नाश्रीयते इत्यन्यत्र विस्तरः। लक्ष्यं तथा अपेक्षितं, लक्ष्ये ष्टुत्वं नापेक्षितम्, अतः लक्ष्यानुरोधात् एव प्रकृते यथोद्देशपक्षः नाश्रीयते, कार्यकालपक्ष एव आश्रीयते इति। यथोद्देशपक्षः यथा राज्ञः इत्यस्य रूपसाधनवेलायाम् अस्माभिः आश्रितः आसीत् इति भवन्तः स्मरेयुः वा न वा? तद्वद् प्रकृते तस्य आश्रयणं न क्रियते, अत्र कार्यकालपक्षस्य एव आश्रयणं क्रियते। एवं किल? तत्र पूर्वमुक्तं खलु, तत्र राज्ञः इत्यस्य साधनवेलायां न च अल्लोपः स्थानिवत् पूर्वत्रासिद्धे तन्निषेधात् नापि बहिरङ्गतया असिद्धः यथोद्देशपक्षे षाष्ठीं परिभाषां प्रतिश्चित्वस्य असिद्धतया अन्तरङ्गाभावे परिभाषायाः अप्रवृत्तेः इत्युक्तं। तत्र जनयोर्ज्ञः राज्ञः राज्ञा इत्यादीनि रूपाणि साधितानि। तत्रत्यः विचारः स्पष्टश्चेत् अत्र विचारः सरलतया अवगन्तुं शक्यः। तत्र यथोद्देशपक्षमादाय कार्यं साधितं वर्तते, यतोहि ष्टुत्वमपेक्षितं, प्रकृते यथोद्देशपक्षमादाय लक्ष्यस्य सिद्धिः न भविष्यति, ष्टुत्वं अत्र अनपेक्षितम् अपि ष्टुत्वं भविष्यति, तस्मात् अनिष्टं रूपम् अत्र फलितं भविष्यति, तस्मात् अनिष्टात् रूपात् रक्षणाय तत्र कार्यकालपक्षः आश्रितः वर्तते। अत एव तत्र उक्तं कार्यकालपक्षे बहिरङ्गस्य अल्लोपस्य असिद्धत्वात् वा, नाम बहिरङ्गः यः अल्लोपः वर्तते तस्य असिद्धत्वम् अत्र भवत्येव इति अन्यत्र विस्तरः। नाम यथा प्रकृते च, नाम यथोद्देशपक्षः नाश्रीयते, लक्ष्यानुरोधेन कार्यकालपक्ष एव आश्रीयते इति अस्मिन् विषये अन्यत्र विस्तारपूर्वकम् उक्तं वर्तते इति भावः।
समीचीनम्। अस्य इतोपि सूक्ष्मतया अस्माभिश्च विवरणं समग्रमपि पूर्वं प्रतिपादितं वर्तते, भवन्तः तज्जानन्ति एव। एवं खलु? ततः अग्रे उच्यते, अथ प्रियाष्टन् शब्दस्य आत्वपक्षे विशेषमाः इति। आम्, तर्हि एतावता यानि रूपाणि अस्माभिः अत्र साधितानि तानि रूपाणि तत्र आत्वा भावपक्षे खलु साधितानि। एवं किल? तत्र मूले इदमपि उक्तं खलु, प्रियाष्टना इत्यादि, नाम इत्यादीनि अन्यानि रूपाणि अत्र सिद्ध्यन्ति इति भावः। तर्हि प्रियाष्टना इति तृतीयाविभक्तेः एकवचने किल रूपं, द्विवचने प्रियाष्टभ्यां नैव, अत्र आत्वं खलु जातं वर्तते, अतः द्विवचने तत्र आत्वे सति प्रियाष्टाभ्याम् इति खलु भवेत्, बहुवचने प्रियाष्टाभिः। यतः आत्वं तु भिसि परतोपि भवति, हलादिविभक्तिः यदा परतः भवति तदा भवत्येव खलु, अष्टन आविभक्तौ इत्यनेन। अतः परन्तु नकारस्य लोपः नैव, नकारस्तु तत्र न स्थितः एव, सत्यम्। अतः प्रियाष्टाभ्यां प्रियाष्टाभिः, चतुर्थ्यां प्रियाष्टने प्रियाष्टाभ्यां प्रियाष्टाभ्यः, पञ्चम्यां प्रियाष्टनः प्रियाष्टाभ्यां प्रियाष्टाभ्यः, षष्ठ्यां प्रियाष्टनः प्रियाष्टनोः प्रियाष्टनां, सप्तम्यां प्रियाष्टनि प्रियाष्टनोः प्रियाष्टासु। एवम् अत्र रूपाणि वक्तव्यानि। एवमेव खलु, हलादिविभक्तिः यदि परतः वर्तते तदापि आत्वं तु भवत्येव खलु। आम्, अल्लोपः न भवति। ओ नैव, परन्तु आत्वा भावपक्षे खलु एषः सर्वोपि विचारः, नाम नकारस्य आत्वं यदा न भवति। तर्हि तु मया रूपेषु किञ्चित् सम्यक् नोक्तं, पुनः वक्तव्यं। प्रियाष्टना इति सिद्धं खलु, द्विवचने प्रियाष्टभ्याम् इति वक्तव्यं, यतः आत्वस्य अभावपक्षे इदं चिन्त्यमानं वर्तते। बहुवचने प्रियाष्टभिः, चतुर्थ्यां प्रियाष्टने प्रियाष्टभ्यां प्रियाष्टभ्यः, पञ्चम्यां प्रियाष्टनः प्रियाष्टभ्यां प्रियाष्टभ्यः, षष्ठ्यां प्रियाष्टनः प्रियाष्टनोः प्रियाष्टनां, सप्तम्यां प्रियाष्टनि प्रियाष्टनोः प्रियाष्टसु इत्येवं रीत्या रूपाणि भवेयुः इति अहं चिन्तयामि। इमानि सर्वाणि अपि रूपाणि अग्रे मूले अपि वक्ष्यन्ते, तथापि यदि वयम् अत्रापि वक्तुम् एकवारम् अभ्यासं कुर्मः तर्हि अस्माकम् अग्रे सौकर्यं भविष्यति, विषयस्य च स्पष्टता अपि भविष्यति। तर्हि गौणत्वे अष्टनशब्दः यः वर्तते, प्रियाष्टन् इत्यत्र यः लब्धः वर्तते, तस्य गौणत्वे सति गौणत्वे आत्वाभावपक्षे च, आत्वाभावश्च अस्माभिः अष्टनो दीर्घात् इति नियमानुसारम् इति ज्ञापकं पुरस्कृत्य साधितः इत्यपि वयं जानीमः। एवं खलु? ततः तदेव अग्रे कथयति। किं कथयति? अथ प्रियाष्टन् शब्दस्य आत्वपक्षे विशेषमाः। इदानीम् आत्वपक्षे चर्चा क्रियमाणा वर्तते, पश्यामः। जश्चसोरिति मूले पश्यन्तु। जश्चसोः अनुमीयमानम् आत्वं प्राधान्ये एव न तु गौणतायाम् इति। एवं किल? नाम जश्चसोः अनुमीयमानम् आत्वं, नाम यस्य अनुमानं पूर्वं क्रियते स्म। किम्? अष्टाभ्य औष्
एवं खलु नाम कृताकारात् अष्टनः परतः जस् अपि च शस् इत्यस्य औष् इति भवति इति खलु तत्र उच्यते। तर्हि हलादिविभक्तौ परतः एव यदि आत्वं स्यात् तर्हि किमर्थम् अष्टाभ्यः औष् इति कथयति? अष्टभ्यः औष् इति खलु कथनीयं वा न वा? अतः तद्यद् आत्वं वर्तते तस्य आत्वं तु जसि शसि चापि परतः भवत्येव इति तत्र उच्यते वा न वा? वस्तुतः जसि शसि परतः अपि आत्वम् अपेक्षितम् एव, अतः एव इष्टं रूपं खलु लभ्यते वा न वा? अन्यथा जसि परतः शसि परतः वा नकारः यः वर्तते तस्य तु भत्वं भवत्येव, भत्वा तत्र नकारस्य श्रवणं भवेत् एव, एवं किल? अपेक्षितानि रूपाणि न च लभ्येरन्, अतः एव जसि परतः शसि परतः अपि तत्र आत्वम् अपेक्षितमेव वर्तते इति अस्माभिः युक्त्या तत्र प्रतिपादितं खलु। नाम तत्र अष्टाभ्य इति वचनेन एव जसि शसि परतः नाम कृदाकारात् अष्टनः परतः जस् अपि च शस् इत्यनयोः औषविधानद्वारा एव अस्माभिः तत्र अयं निर्णयः स्वीकृतः। एवं खलु? अतः तत्र कथयति अथ प्रियाष्टन् शब्दस्य आत्वपक्षे विशेषमाह नाम विशेषं कथयति किं जश्शसोरिति नैव तत्तु जातं न इदमेव पठ्यमानं वर्तते। जश्शसोः अनुमीयमानम् आत्वं प्राधान्ये एव नाम जश्शसोः परतः तु यदा आत्वं तत् प्राधान्ये एव भवति नाम अष्टन् शब्दः यत्र शुद्धः प्रयुक्तः वर्तते तत्र एव गौणत्वं यद् वर्तते तदेव उक्तं खलु, न तु गौणतायां तत्र न, तदेव तत्र व्याख्याता कथयति अष्टाभ्यः औष् इति जश्शसोः औषादेशविधौ कृतात्वनिर्देशात् ज्ञाप्यमानम् आत्वम् अष्टन् शब्दस्य प्राधान्ये सत्येव भवति। एवं खलु? न तु उपसर्जनत्वे अपि, उपसर्जनत्वं नाम गौणत्वे न भवति। कथमिदमुच्यते? अष्टाभ्य इति बहुवचननिर्देशात्। इदं कथमुच्यते? अत्र ज्ञापकं किमपि वर्तते वा अथवा सिद्धान्तस्य पुष्टिः अथवा तादृशः सिद्धान्तः कश्चन अस्ति वा येन इदम् उपपन्नं स्यात्? तदेव तत्र उक्तम् अष्टाभ्य इति बहुवचननिर्देशात् नाम बहुवचननिर्देशात् इदं भवति इति भावः। एवं किल? कथयति अन्यथा हा हा इति पञ्चम्यन्तवत् अष्टा औष् इति निर्दिशेत्। एवं खलु? हा हा इति भवति खलु, तस्य पञ्चमी विभक्तेः एकवचनमेव किं? हा हा। तर्हि अष्टा औष् लाघवमपि भवति स्म इत्येव निर्दिशेत् इति षणान्ताषट् इति सूत्रे भाष्ये स्पष्टं। षणान्ताषट् इति सूत्रे भाष्ये भाष्यकारेण एवं तत्र उक्तं वर्तते। तथापि तत्र अष्टाभ्यः इत्युक्तम्। अष्टाभ्यः इति नाम अष्टा औष् इति वक्तव्यापेक्षया अष्टा औष् इति यदुक्तं तद्वचनेन एव तत्र इदं ज्ञातं भवति यत् अत्र जश्शसोः तत्र योऽयं नैव नाम जश्शसोः अनुमीयमानम् आत्वम् अर्थात् जसि परतः शसि परतः च अष्टन् शब्दस्य यदात्वं वर्तते तद् प्राधान्ये एव भवति, गौणतायां तु न भवति इति। एवं खलु? विस्तरस्तु भाष्ये द्रष्टव्यः इतोपि। अग्रे कथयति ततः किमित्यतः नाम तेन किं? तदेव कथयति तेनेति इति अग्रे।
तेन प्रियाष्टनो हलादावेव वैकल्पिकम् आत्वम् इति। नाम कथयति अष्टन् शब्दस्य गौणतायां जश्चसोः विषये आत्वाभावेन इत्यर्थः। हलादावेव वैकल्पिकत्वम् इत्युक्तं खलु। नाम हलादावेव नाम अष्टन आविभक्तौ इत्यत्र अष्टनः इत्येकवचननिर्देशेन अष्टन् शब्दार्थस्य प्राधान्याश्रयणे मानाभावादिति भावः। एवं खलु। नाम अष्टनाविभक्तौ इत्यत्र अष्टनः इति एकवचनं कृतं खलु। अष्टनः इति एकवचननिर्देशेन अष्टन् शब्दार्थस्य प्राधान्याश्रयणे नाम अष्टन् शब्दार्थः यः वर्तते तस्य प्राधान्याश्रयणमेव कर्तव्यं। तत्र मानाभावादिति भावः, तत्र प्रमाणं नास्ति इति। वा न वा? एवं किल, अवगतं किल? नाम जश्चसोः तु वारणं कृतं, परन्तु हलादिविभक्तिः यदा परतः भवति तदा तु भवत्येव। तदा तु गौणे अपि आत्वं भवत्येव। तत्र प्राधान्ये एव आत्वं भवति इत्यत्र मानम् अथवा प्रमाणं नास्ति इति आशयः अस्ति पङ्क्तेः। नाम अष्टनाविभक्तौ इत्यत्र अष्टनः इति एकवचननिर्देशेन केवलेन अष्टन् शब्दार्थस्य नाम अष्टन् शब्दार्थः यः वर्तते तस्य प्राधान्याश्रयणे मानाभावात् नाम प्राधान्ये एव भवतु इत्यत्र प्रमाणं किमपि नास्ति। यथा जश्चसोः परतः तु आत्वं प्राधान्ये एव भवति, गौणतायान्न भवति इत्यत्र भाष्यस्य प्रामाण्यं यद्दृष्टं तद्वद् हलादिविभक्तौ परतः गौणत्वे सत्यपि अष्टनशब्दस्य तत्र आत्वन्न भवतु इत्यत्र मानाभावः, तत्र प्रमाणं नास्ति। कथयति गौणमुख्योर्मुख्यकार्यसम्प्रत्ययः इत्यपि अत्र न प्रवर्तते। गौणमुख्ययोः मुख्ये एव कार्यसम्प्रत्ययः नाम मुख्ये नाम यत्र तस्य प्राधान्यं वर्तते तत्रैव तत्र कार्यस्य प्रवृत्तिः भवति इत्यत्रापि अत्र इति अपि अत्र न प्रवर्तते। कुतः? कथयति तथा सति अष्टाभ्य औष् इत्यत्र बहुवचनवैयर्थ्यात् इति बोध्यं। यदि तस्यापि अत्र प्रवृत्तिः स्यात् गौणमुख्ययोः मुख्यकार्यसम्प्रत्ययः तर्हि अष्टाभ्य औष् इति बहुवचनवैयर्थ्यात् नाम बहुवचनस्य वैयर्थ्यं भवति स्म इति बोध्यं। यदि गौणमुख्यन्यायः अत्र प्रवर्तते स्म तर्हि अष्टाभ्य औष् इत्यत्र अष्टाभ्य इति बहुवचनं यदुक्तं तस्य वैयर्थ्यं कथम् इत्यपि जिज्ञासा जायते खलु। नाम अष्टाभ्य औष् इति नाम अष्टन् शब्दः यः वर्तते सः प्रमुख नाम अनुपसर्जनत्वम् अर्थात् मुख्यत्वं कदा प्राप्नोति यदा नित्यबहुवचनान्ततया उपयुज्यते। गौणत्वं कदा प्राप्नोति यदा एकवचनान्ततया द्विवचनान्ततया अपि प्रियाष्टन इत्यादिषु शब्देषु प्रयुज्यते तदा तस्य गौणत्वं भवति। तर्हि गौणमुख्योः मुख्यकार्यसम्प्रत्ययः इति यदि भवति स्म तर्हि मुख्यार्थद्योतकत्वनिमित्तम् अष्टाभ्य इति बहुवचनं यद् प्रयुक्तं वर्तते तस्य वैयर्थ्यं खलु भवति स्म। अतः गौणमुख्ययोः मुख्यकार्यसम्प्रत्ययः इति अपि न्यायः अत्र न प्रवर्तते। कथयति हलादौ एव इति एवकारेण जश्चसोः अपि आत्वस्य पक्षेऽपि व्यावृत्तिः अनूद्यते इति। इत्यतः वयं नाम एषा या पङ्क्तिः वर्तते अस्याः पङ्क्तेः समन्वयनपूर्वकं तत्र वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव वयम् एतस्य पाठस्य सम्पन्नतां कुर्मः। मङ्गलं कुर्मः।
मुनित्रयीन् नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र एषः 32तमः पाठः सम्पन्नतां गतः। अग्रिमे पाठे अत्र तदेव प्रियाष्टन् इति शब्दस्य विचारमादाय एव पुनः उपस्थितः भवामः। तावता नमः सर्वेभ्यः श्रोतृभ्यः।